हरिः ओम्। भाष्यापाकः द्वितीयः इत्यस्य अद्य चतुर्विंशः अन्तिमश्च पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं विषयसूच्याम् अवशिष्टः विषयः लकारः इति। तत्र द्वौ एव लेखौ स्तः, सरलौ लेखौ। प्रथमे लेखे लृङ् लकारस्य अध्ययनं, द्वितीये लेखे लिट् लकारस्य अध्ययनं करिष्यते। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 83-अधिकशततमः पाठः लृङ् लकारस्य प्रयोगः कुत्र भवति इत्यस्मिन् विषये किञ्चित् विवृणोति। तत्र आदौ सूत्रमेव पश्यामः। लृङ् लकारस्य विधानं तृतीयाध्यायस्य तृतीये पादे विद्यमानेन लिङ् निमित्ते लुङ् क्रियातिपत्तौ अनेन सूत्रेण क्रियते। सरलमेव सूत्रं। लृङ् लकारः कदा प्रयुज्यते इति चेत् लिङ् निमित्ते। लिङ् लकारः यत्र भवितुम् अर्हति तादृशेषु स्थलेषु लृङ् लकारः प्रयुज्यते यदि तत्र क्रियातिपत्तिः इति कश्चन अधिकः विशेषः अपि अस्ति। तत्र लिङ् लकारः बहुषु स्थलेषु अष्टाध्याय्यां प्रयुक्तः अस्ति। तस्य विधानं बहुषु सन्दर्भेषु कृतमस्ति। परन्तु तत्र व्याख्यानानाम् आधारेण एतत् स्पष्टीभवति यत् तृतीयाध्यायस्य तृतीये पादे हेतुहेतुमतोर्लिङ् इति सूत्रेण लिङ् लकारस्य यः अर्थः उच्यते तस्मिन् अर्थे लृङ् लकारः प्रयुज्यते। अतः अन्ये भिन्नाः अर्थाः अपि सन्ति यत्र लिङ् लकारः प्रयोक्तुं शक्यते, परन्तु लृङ् लकारस्य विषये लिङ् निमित्ते इति यत्र निर्देशः क्रियते तत्र प्रामुख्येण हेतुहेतुमतोर्लिङ् इति सूत्रं स्वीकृतम् अस्ति। अतः हेतुहेतुमतोर्लिङ् इति सूत्रेण यः हेतुहेतुमद्भावः इत्युक्ते कार्यकारणभावः, if something then something, one thing dependent on other, एतादृशः हेतुहेतुमद्भावः कार्यकारणभावः यत्र विद्यते तत्र हेतुहेतुमतोर्लिङ् इति सूत्रेण लिङ् लकारः भवितुम् अर्हति। तस्मिन्नेव अर्थे लिङ् निमित्ते लुङ् क्रियातिपत्तौ इत्यनेन लृङ् लकारः अपि भवितुम् अर्हति। अतः एकं कार्यं भवति चेद् अपरं कार्यं भवति इति अत्र आशयः। परन्तु तत्र केवलं हेतुहेतुमद्भावः भवेत् इति पर्याप्तं नास्ति। तत्र सूत्रे किमुच्यते? लिङ् निमित्ते लुङ् क्रियातिपत्तौ। अतः हेतुहेतुमद्भावः तु अवश्यं भवेत्, परन्तु तेन सह क्रियातिपत्तिः अपि तत्र स्यात्। किं नाम क्रियातिपत्तिः? क्रियायाः अतिपत्तिः, अनिष्पत्तिः, नॉन एक्सिस्टेंस और नॉन कंप्लीशन ऑफ द क्रिया, क्रिया नैव भवति इति आशयः। अतः तत्र हेतुहेतुमद्भावः अस्ति इत्युक्ते इफ फर्स्ट देन सेकेंड एतादृशः अर्थः अस्माभिः इष्यते, परन्तु तत्र क्रिया नैव भवति इत्युक्ते फर्स्ट डिड नॉट हैपन therefore second did not happen, or first will not happen therefore second will not happen, यत्र एतादृशः अनिष्पत्तिः इति विषयः अपि अस्ति तथा च हेतुहेतुमद्भावः अस्ति, तत्र लृङ् लकारः प्रयुज्यते। अतः एकं कार्यं न भविष्यति चेत् अपरं न भविष्यति इति अत्र आशयः। The two actions are linked together
and we want to emphasize the fact that the first is not happening. It is not a simple cause and effect relationship. It has an additional component of negation on it. Kriyati pattihi. First action is not happening. Therefore, don't be surprised if the second action does not happen. Iti atra ashayah. Idam sutram भविष्यति इति शब्दस्य अनुवृत्तिरूपेण ग्रहणं करोति. अतः लिङ् निमित्ते लुङ् क्रियातिपत्तौ इत्यस्य सूत्रस्य अर्थविधानसमये लृङ् लकारः केवलं भविष्यति काले एव प्रयुज्यते. So we have two things. There is a karya karana bhava, that is first, and then there is a kriyatipatti, that is second, but everything is being discussed in the context of bhavishyat kala. Ekam karyam na bhavishyati aparam na bhavishyati iti atra ashayah. Udaharanam pashyamah. Suvrushtihi ched abhavishyat subhiksham abhavishyat. Understand this. अभविष्यत् इति लृङ् लकारस्य रूपमस्ति. प्रायेण सर्वैः लृङ् लकारः इत्युक्ते कः, तस्य रूपाणि कथं भवन्ति इति सर्वं ज्ञायते इति मन्ये. अतः अत्र अभविष्यत् इति लृङ् लकारस्य रूपं तस्य कथं प्रयोगः कृतः अस्ति. सुवृष्टिः चेद् अभविष्यत्, if it rains properly and sufficiently, subhiksham abhavishyat, the vegetables will grow and there will be prosperity. अतः अत्र हेतु हेतुमद् भावः अस्ति. Causal relationship is there. Rain falling in appropriate amount and prosperity or proper growth of vegetation and so on. सुवृष्टिः भविष्यति चेत् सुभिक्षं शक्यम्. परन्तु तादृशी सुवृष्टिः इदानीं न शक्या इति अपि तत्र आशयः अस्ति. This is not a simple cause effect relationship. You also have a kriyatipatti. This becomes more complicated because we are talking about future. If we are talking about past, this becomes very easy. Because the rain did not happen, therefore the crop did not grow. परन्तु तादृशः अर्थः नास्ति. अत्र भविष्यत्कालवाचिनी क्रिया उच्यते. अग्रे भविष्यति काले यदि सुवृष्टिः भवेत् तर्हि सुभिक्षम् अवश्यं भवेत्, परन्तु तादृशं न सम्भवति. Maybe the weather department has told, or maybe the rainy season is almost over and still the sufficient rain has not fallen, whatever it may be. But भविष्यति काले एका क्रिया न भवति, अतः अपरा क्रिया अपि न भवति इति आशयः. And the point to note is that there is no nakara in the sentence at all. We are not saying suvrushtihi ched na abhavishyat, subhiksham na abhavishyat. There is no negation in the sentence. Negation is implied within the lakara. Ling nimittel rung kriyati pattau. That's the negation. So the rung lakara itself, bhavishyat. I always say this, that consider this as a kind of negation. Bhavishyat. It's not how the grammar defines it, but it helps us to understand what's going on. So suvrushtischet bhavishyat. The rain is not going to happen, therefore subhiksham will not happen. Suvrushtihi bhavishyati chet subhiksham shakyam, परंतु इदानीं सुवृष्टिः नैव शक्या, अतः अत्र सुभिक्षम् अपि प्रायेण न शक्यम् इति आशयः. अन्यद् उदाहरणं पश्यामः. देवदत्तम् आह्वास्यत् चेद् शकटं न पर्याभविष्यत्. So Devadattam Ahvasyat. If you call Devadatta for driving your vehicle, so Devadatta is an expert driver. He can drive the vehicle through the complex roads and hills and slopes and so on. So if you call Devadatta, then there is guarantee that you will not meet with a mishap or you will not meet with an accident during your journey. देवदत्तम् आह्वास्यत्. यदि भवान् देवदत्तस्य सारथ्यं स्वीकृत्य आगमिष्यति तर्हि शकटस्य दुर्घटना न भविष्यति. So this na
is न पर्या भविष्यत्. पर्या भविष्यत् इत्युक्ते दुर्घटना भवति. तादृशं न भविष्यत्. This is the main sentence. But because there is a rung lakara, the entire meaning is flipped. Because Devadatta is not available, you are not able to bring him as your driver. Therefore, there are chances that there will be mishap in your journey. So the road is so complex that the only person who can drive safely through that road is Devadatta. Unfortunately, he is not available. So don't be surprised if you end up in a mishap on the road. देवदत्तम आह्वास्यत् चेत् न शकटं पर्या भविष्यत् इत्युक्ते देवदत्तस्य सारथ्यं तत्र न संभवति, अतः शकटस्य दुर्घटना प्रायेण भविष्यति इति अर्थः. अनेन प्रकारेण अत्र लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति सूत्रेण हेतु हेतुमद्भावः अस्मिन् सन्दर्भे यत्र क्रियातिपत्तिः अपि अस्ति तत्र लृङ् लकारस्य प्रयोगः क्रियते. I want to emphasize this point once again. Suvrushtisched abhavishyat, subhiksham abhavishyat. On the face of it, it might mean that if the rain happens, then the prosperity will happen. The meaning is almost same, but technically speaking there is also an extra component of kriyatipatti. Suvrushtihi na bhavishyati atah subhiksham naiva bhavishyati naiva sambhavati iti tatra ashayah asti. This kriyatipatti should not be forgotten when lrung lakara gets used. अत्र अनेन सूत्रेण लृङ् लकारस्य प्रयोगः भविष्यति काले एव भवति. भविष्यति इति शब्दस्य तत्र अनुवृत्तिरूपेण ग्रहणं क्रियते. परन्तु अस्मादेव सूत्रात् अग्रे विद्यमानं सूत्रं, सो लिङ् निमित्ते लृङ् क्रियातिपत्तौ भूते च, इम्मिडियेट्ली नेक्स्ट सूत्रं भूते च, सः एव सन्दर्भः, लिङ् लकारस्य अर्थः हेतु हेतुमद्भावः क्रियातिपत्तिः. एतादृशेषु सन्दर्भेषु भूतकालस्य विषये अपि लृङ् लकारस्य प्रयोगः भवति. So same pair of sentences, suvrushtisched abhavishyat, subhiksham abhavishyat, would also mean that in the past, had there been rain, there would have been proper vegetation. But because there was no rain, there was no proper vegetation or proper growth of vegetables. That second meaning is also implied by the same sentence. Ataha suvrushtischet abhavishyat subhiksham abhavishyat इति वाक्यस्य अर्थः एकस्य सूत्रस्य आधारेण भविष्यति भवितुमर्हति, अपरस्य सूत्रस्य आधारेण भूते अपि संभवति. अतः तत्र सन्दर्भं दृष्ट्वा, by looking at the context, you need to decide whether the lrung lakara is used in the sense of future or it is used in the sense of past. अतः तत्र हेतु हेतुमद्भाव is common, kriyatipatti is also common. What differs is the kala. Examples will also be common, only the kala will differ. So ling nimitte lrung kriyatipattau ittenena bhavishyati lrung lakaraha. अग्रिमं सूत्रं भूते च इत्यनेन भूतकालस्य सन्दर्भे अपि लृङ् लकारः. तत्र भवतां पुस्तके भूतकालस्य विषये साहित्यात् द्वे उदाहरणे स्वीकृत्य दत्ते स्तः. पश्यामः. विक्रमोर्वशीये अयं श्लोकः दृश्यते. यदि सुरभिम् अवाप्स्यः तन्मुखोच्छ्वासगन्धं तव रतिः अभविष्यत् पुण्डरीके किमस्मिन्. So the verbatim meaning is not needed, but let's actually go through this very beautiful shloka. So atra कश्चन भ्रमरः अस्ति, तम उद्दिश्य इदं वाक्यम अयम श्लोकः उच्यते. So he is talking with that particular Brahmara. That Brahmara is sitting on a pundarika, on a flower, on a lotus, and he's trying to enjoy the nectar of that lotus. And the poet says, Pundarike tava ratihi, your love, your attraction towards this flower, kim asmin pundarike tava ratihi abhavishat. Was it possible for you to get attracted to this flower if
यदि सुरभिम अवाप्स्यः तन्मुखो श्वासगंधम त्वया मम प्रिया तस्याः मुखस्य निश्वासस्य गंधः यदि घ्रातः स्यात्. If you would have experienced the surabhi, the sugandha of the uchvasa of my beloved, you would be so much attracted to that particular gandha that you would not have come and enjoyed the nectar of this flower. हे भ्रमर, त्वया मम प्रिया कदापि नैव दृष्टा भवेत्. कुतः इति चेत् यदि त्वया मम प्रियायाः मुखस्य निश्वासस्य गन्धः घ्रातः स्यात्, तर्हि अत्र आगत्य अनेन कमलेन तव मित्रता नैव अभविष्यत्. The Brahmara could not get the gandha of the beloved, therefore he ended up having an association with the Pundarika इति अत्र आशयः. अस्मिन्नेव सन्दर्भे अभिज्ञानशाकुन्तलात् उद्धृत्य अन्यः श्लोकः दत्तः अस्ति. सिद्ध्यन्ति कर्मसु महत्सु अपि यन्नियोज्याः सम्भावना गुणम् अवेहि तमीश्वराणां किं प्राभविष्यत् अरुणः तमसां वधाय तं चेत् सहस्रकिरणः धुरिना करिष्यत्. Again, very simple shloka. Mahatsu karmasu yanniyojyaha. When some ordinary people are employed for some great work and they succeed in that great work, there will definitely be some support from non-ordinary people who are basically managing, looking, controlling entire thing. So after getting the blessings or support from the Ishvara is the senior ones, superior ones. So after getting the blessing from them only, it is possible for ordinary people to do non-ordinary tasks. And then he gives a specific example. So this is Arthantaranyasa. In one part, he's stating a general observation. In the second part, he's giving a specific example. Kim prabhavishat arunaha tamasam vadhaya tam chet sahasrakiranaha dhurina karishat. Aruna, who is the Sarathi of the chariot of Surya, this Aruna is in one way responsible for destroying the darkness. Because Aruna carries the sun, and because of the sun's brightness, the darkness goes away. But when Aruna is able to destroy the darkness, it is primarily because the sun is sitting in that chariot. So even if we say Arunaha tamasam vadhaya prabhavishat, तथापि तत्र सहस्रकिरणः सूर्यः धुरि on that wheel, on that ratha, yadi na karishat, if Surya would not have allowed him to sit on that ratha, it was not possible for Aruna to destroy the darkness. अतः यदा भृत्याः महत्सु कार्येषु यशः प्राप्नुवन्ति तदा तत्र श्रेष्ठानां साहाय्यम् अवश्यं भवति. यदि सूर्यः अरुणं स्वरथस्य सारथिरूपेण न अयोक्ष्यत्, अगेन दिस इज भूतकाल, तर्हि अरुणः अन्धकारनिवारणं कथं कर्तुं शक्नुयात्. अतः अरुणः तमसां वधाय किं प्राभविष्यत् यदि सहस्रकिरणः तं धुरि नाकरिष्यत्. Again, lrung lakara has been used to indicate the relationship along with the kriyatipatti, and the context is of bhutakala. Anena prakareण bhutakale api bhavishyati kale api lrung lakarasya प्रयोगः संभवति. इदानीम् एतत् सर्वम् उक्त्वा युष्माकं पुस्तके अग्रे लृङ्लकारस्य केचन पर्यायाः अपि निर्दिष्टाः वर्तन्ते. एते पर्यायाः कथं सम्भवन्ति इति चेत् लृङ्लकारः इत्युक्ते किम्? तत्र हेतुहेतुमद्भावः अस्ति. अतः तत्र लिङ्लकारस्य अपि प्रयोगः भवितुमर्हति. तत्र भविष्यत् कालः अस्ति, अतः तत्र लृट् लकारस्य अपि प्रयोगः भवितुम् अर्हति. अतः
लृङ्लकारस्य स्थाने सामान्यरूपेण विधिलिङ्लकारस्य प्रयोगः अपि सम्भवति। सुवृष्टिश्चेद् अभविष्यत् सुभिक्षम् अभविष्यत् इत्यस्य स्थाने यदि सुवृष्टिः भवेत् तर्हि सुभिक्षं भवेत्, परन्तु तथा न दृश्यते. So that tatha na drishyate has to be added at the end because there is a kriyatipatti. But as long as you add that extra fragment, यदि सुवृष्टिः भवेत् तर्हि सुभिक्षं भवेत् इति वक्तुं शक्यते. अतः विधिलिङ्गलकारस्य आधारेण अपि कथञ्चित् लृङ्लकारस्य निर्देशः, तादृशस्य अर्थस्य निर्देशः सम्भवति. अत्र इदं वाक्यं विशिष्टं कालं न दर्शयति. सो विधिलिङ्ग् लकार इज नॉट यूज्ड इन अ पर्टिकुलर लकार. अतः सन्दर्भम् अनुसृत्य कालस्य निर्णयः करणीयः. लृङ् लकारस्य विषये अपि तादृशमेव अस्ति. लृङ् लकार कैन बी यूज्ड इन द भूतकाल, इन द भविष्यत्काल. सन्दर्भं दृष्ट्वा लृङ् लकारस्य कस्मिन् अर्थे प्रयोगः कृतः अस्ति इति निर्णयः करणीयः. भविष्यति काले यदि लृङ् लकारः प्रयुज्यते तर्हि तत्र लृट् लकारस्य प्रयोगः अपि सम्भवति. सुवृष्टिश्चेद अभविष्यत् तदेव उदाहरणं. यदि सुवृष्टिः भविष्यति तर्हि सुभिक्षं भविष्यति, परन्तु सुवृष्टिः न भविष्यति इति भासते. एतत् सर्वं लेखितुं शक्यते. अतः तत्र बृहत् वाक्यं भवेत् इति सर्वम् अस्ति, परन्तु टेक्निकली स्पीकिंग लृङ् लकारस्य स्थाने अन्यः लकारः भवितुम् अर्हति. अस्य द्वे उदाहरणे अत्र पुस्तके दत्ते स्तः. अत्र भविष्यति काले लृट् लकारः अवश्यं प्रयुक्तः दृश्यते. लिङ् लकारः तु अत्र कालसामान्ये इत्युक्ते विशिष्टं कालं विना प्रयुक्तः दृश्यते. So we have one example where we don't talk about the kala. We have another example where we talk about explicitly bhavishyat kala. अतः तत्र भूतकालस्य विषये अपि तादृशः पर्यायः वर्तते वा? Is there a way where we can explicitly use a bhutakala and have a replacement for a lrunglakara? इति प्रश्नः पृच्छते चेत् भूते काले प्रयुक्तस्य लृङ्लकारस्य स्थाने तादृशः लकारः न प्रयुज्यते. यू कैनॉट से यदि सुवृष्टिः अभवत् तर्हि सुभिक्षम् अभवत्. तादृशः प्रयोगाः न सन्ति. अतः भविष्यति काले तत्र पर्यायः अस्ति, कालसामान्ये तत्र पर्यायः अस्ति, परन्तु विशिष्टरूपेण भूते काले तादृशः पर्यायः नास्ति. अतः साहित्ये लृङ्लकारस्य भूतकालसम्बन्धिनः प्रयोगाः प्राचुर्येण सन्ति इति लघुसिद्धान्तकौमुद्याः भैमीव्याख्यायां निर्देशः दृश्यते. कः अर्थः? लृट् लकारः इज वन ऑप्शन, लिङ् लकारः इज अनदर ऑप्शन, परन्तु भूतविशिष्टः तत्र पर्यायः नास्ति. अतः सामान्यरूपेण लृङ् लकारस्य प्रयोगः भूतकालविशिष्टा क्रियातिपत्तिः यत्र हेतुहेतुमद्भावः अपि अस्ति एतादृशेषु स्थलेषु भवति इति तत्र लघुकौमुद्याः भैमीव्याख्यायां निर्देशः कृता वर्तते. इदानीम् अग्रे एतत् सर्वम् उक्त्वा लृङ्लकारस्य रूपसिद्धेः विषये लघुरूपेण द्वौ अंशौ उक्तौ स्तः. तत्र लृङ्लकारस्य रूपं कथं साधनीयम्? So most of us already know how to create the forms of lृङ्लकार. So we have भू धातु, तत्र भविष्यति इति प्रथमं लृट् लकार सदृशं रूपं, तदनन्तरं तत्र लङ् लकार सदृशः प्रत्ययः. सो भविष्यति इत्यस्य स्थाने भविष्यत्, तदनन्तरं तत्र अ इत्यपि आयोज्यते, अभविष्यत् इति रूपं सिद्ध्यति. अतः लृङ् लकारे इडागमः अपि भवति, अभविष्यत् देयर इज इडागम, एंड अडागमः अपि भवति, अभविष्यत्. सो लृङ् लकारस्य विषये इडागमः अपि सम्भवति, अडागमः अपि सम्भवति. तत्र इडागमः कथं भवति इति चेत् लृट् लकार सदृशः एव भवति. सो लृट् लकार हैज अ सर्टेन स्पेसिफिक रूल्स अबाउट इडागम. यद्यपि तत्र धातुः मूलरूपेण अनिट् अस्ति, क्रू फॉर एग्जांपल इज एन अनिट् धातु, परन्तु तत्र लृट् लकारे करिष्यति इडागमं कृत्वा रूपं भवति. So root lakara has a specific set of rules of idagama. All these rules just are copied for the lrung lakara.
because the form, the prakriya itself goes exactly on the same lines. Same lakara vikarana comes over there. Sya. Atah atra इडागमः अपि लृट् लकार सदृशः एव भवति इत्युक्ते धातोः लृट् लकारस्य रूपे यत्किमपि आवश्यकम् अङ्गं तद् निर्माय हल् लकारस्य प्रत्ययाः तत्र भवितुम् अर्हन्ति. So for example, start with bhu, convert it to bhavishati or bhavishya, and then say abhavishyat. Da becomes dasyati, so adasyat. Nama becomes namsyati, so anamsyat. अनेन प्रकारेण आदौ लृट्लकारसदृशम् अङ्गकार्यं करणीयं तदनन्तरम् अग्रे लृङ्लकारस्य विशिष्टाः प्रत्ययाः तत्र योजनीयाः. एतत् सर्वम् इडागमस्य विषये. अडागमस्य किम्? अडागमः धातोः पूर्वं भवति. So you know all this in the context of लङ् लकार. अडागमः धातोः पूर्वं भवति परन्तु उपसर्गादनन्तरं भवति. So परि प्लस अ प्लस भविष्यत् इति वदामः. पर्यभविष्यत्. So अभविष्यत् इति रूपं तस्मात् पूर्वं परि इति विद्यते. पर्यभविष्यत्. You don't say अपरिभविष्यत्. अपरिभविष्यत् इति अनुचितमस्ति. निस् इति उपसर्गः अस्ति, दुस् इति उपसर्गः अस्ति. तर्हि अडागमस्य उपस्थितौ एतयोः उपसर्गयोः सकारस्य रेफः भवति. सो निस् प्लस अचेष्यत्. ची इति धातुः तत्र अचेष्यत् इति रूपं निस् प्लस अचेष्यत् निरचेष्यत् इति भवति. स becomes र in the prakriya of लृङ्लकार. निस्चेष्यत इति न वक्तव्यम्. So anischeshat is of course wrong. Adagama doesn't go at the back. Adagama comes after the upasarga, before the dhatu. परन्तु तत्रापि सकारस्य रेफः भवति इति स्मर्तव्यम्. निरचेष्यत् इति भवति, निसचेष्यत् इति न भवति. अनेन प्रकारेण अस्मिन् पाठे लृङ्लकारः कुत्र कुत्र भवति इत्युक्ते क्रियातिपत्तिः तथा हेतुहेतुमद्भावः एतौ विषयौ स्तः चेत् भूते नो चेत् भविष्यति इति लृङ्लकारः भवति इति उक्त्वा तस्य कानिचन उदाहरणानि निर्दिष्टानि वर्तन्ते. तथा च प्रक्रियायाम् इडागमः कथं भवति, अडागमः च कथं भवति इत्यस्मिन् विषये वर्णनं कृतमस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 83-तमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 95-तमः पाठः लिट् लकारस्य रूपसिद्धौ आम प्रत्ययस्य अनुप्रयोगस्य विषये किञ्चित् विवृणोति. तत्र निजन्तधातूनां विषये अन्येषामपि केषाञ्चन धातूनां विषये लिट् लकारस्य रूपसिद्धिः यदा क्रियते तदा द्वित्वादिकं कार्यं किमपि न भवति, अपि तु एकया विशिष्टया पद्धत्या तत्र अन्तिमं रूपं सिद्ध्यति. तत् कथमिति चेत् तत्र निजन्तधातोः आदौ आम इति कश्चन प्रत्ययः प्रयुज्यते. So see this, you have the verb chura, you have the nich pratyaya over there, and you add am. So that's the step number 1. And after you add this am, you should apply an appropriate form of the kru dhatu. So kru iti धातुः अस्ति. अस्य धातोः लिट् लकारस्य तत्र नवरूपाणि सन्ति. चकार चक्रतुः चक्रुः, चकर्थ चक्रतुः चक्र, चकार चक्रुव चक्रुम. So we have 9 forms. Whichever form you want to create. So for example, chura iti धातोः लिट् लकारस्य प्रथमपुरुषैकवचनस्य रूपम् अस्माभिः साधनीयम् अस्ति. तर्हि first you apply the nich, then you apply the am, and then you select the corresponding form from this table. So तत्र चुरधातोः प्रथमपुरुषैकवचनस्य रूपम् इष्यते. अतः तत्र चुर प्लस णिच प्लस आम इति कृत्वा
तदनन्तरं क्रू धातोः अपि लिट् लकारस्य प्रथमपुरुष एकवचनस्य रूपं तत्र स्थापनीयम्. So essentially, the final form is chura plus nicha plus am plus chakara, giving rise to chorayan chakara. So the lit lakara form of the chura dhatu is chorayan chakara. अनेनैव प्रकारेण अन्यानि अपि रूपाणि चोरयान् चकार चोरयान् चक्रतुः चोरयान् चक्रुः. So this exact algorithm you have to follow. You take the dhatu, you take the nich pratyaya, you take the am. This is a special pratyaya. This has to be used. You use the am pratyaya and then you use whichever form you want and the corresponding form gets generated. So चुरधातोः उत्तमपुरुष एकवचनस्य रूपं कथं भवेत्? So chura plus णिच plus am, and in this table you select उत्तमपुरुष ekavachanam which is chakara, so it becomes chorayan chakara. अनेन प्रकारेण निजन्तधातूनां विषये अन्येऽपि केचन धातवः सन्ति परन्तु इदानीं तेषां चिन्तनं मास्तु. निजन्तधातूनां विषये प्रामुख्येन लिट् लकारस्य रूपसिद्ध्यर्थं किं क्रियते? आदौ आम् इति प्रत्ययः, तदनन्तरं क्रू इति धातोः लिट् लकारस्य तस्यैव पुरुषस्य तस्यैव वचनस्य रूपं तत्र संस्थाप्यते. Not just kru dhatu, but we have three choices. We can use bhu dhatu, we can use asa dhatu as well. अतः तत्र क्रू एव भवेत् इति न आवश्यकम्. You pick whichever dhatu you want, it does not make a difference. That dhatu does not bring in any meaning. तत्र क्रू धातोः अर्थः भू धातोः अर्थः इति चिन्तनं नावश्यकम्. Chura plus णिच plus am, you select whatever you want. Babhuva will give chorayam babhuva. Ataha tatra you will get three different tables, or in each of the case, say prathama purusha ekavachanam, prathama purusha dvivachanam, you will get three forms. So chorayan chakara, chorayam babhuva, or chorayamasa. सो भू धातोः तत्र टेबल अस्ति, अस धातोः टेबल अस्ति, क्रू धातोः टेबल अस्ति. All that you have to do is create this equation. Chura or any dhatu, katha also, kathayam chakara, kathayam babhuva, kathayamas, and so on. You can do whatever you want. And all these three forms are interchangeable. If you want, you use chorayan chakara or chorayam babhuva or chorayamas. The meaning is going to be same. अतः तत्र dhatu, say katha or chura and so on, plus णिच plus am. That's a special construct. It has to be there. Am plus tatra kru dhatoho, bhu dhatoho, as dhatoho va lit lakarasya tasyaiva purushasya tasyaiva vachanasya rupam tatra prayujyate. This particular prayoga of applying the kru or bhu or asa towards the end is called anuprayoga. Am pratyayat kru ityasya bhu ityasya नो चेत् अस इत्यस्य अनुप्रयोगः भवति इति वैयाकरणाः अत्र वदन्ति. अतः आम प्रत्ययः आदौ, तदनन्तरं क्रू भू अस धातोः तस्यैव पुरुषस्य वचनस्य. Random thing cannot be picked up from the table. It has to be exactly the same location. But you have three choices. You can do kru or bhu or asa. Doesn't matter. But it has to be exactly the same position. So kru bhu asa dhatoः तस्यैव पुरुषस्य तस्यैव वचनस्य अव्यवहितः प्रयोगः. So you cannot say chura plus णिच plus am and then something else and then chakara. That's not acceptable. It has to be a perfect equation without any gaps. अव्यवहितः प्रयोगः यदा भवति कृञ्चानुप्रयुज्यते लिटि. So anuprayujyate is used in the sutra itself. अस्यैव नाम अनुप्रयोगः इति. So choraya, which is chura plus णिच plus am plus chakara or babhuva or masa, chorayan chakara chorayam babhuva chorayamasa. इदानीं
एतत् सर्वम् उक्त्वा अग्रे अस्माकं पुस्तके उच्यते कुत्रचित् कविभिः लिट् लकारस्य कानिचन रूपाणि अनुप्रयोगं विना प्रयुक्तानि दृश्यन्ते. Very rare cases, but famous poets have done this. So for example, you have an example from Raghuvamsha over here. कालिदासेन एतादृशः कश्चन प्रयोगः कृतः अस्ति. पातयाम प्रथममास इति प्रयोगः दृश्यते. तत्र पातय इति मूलः धातुः निजन्तः. तत्र आम इति विशेषः प्रत्ययः. तदनन्तरं वस्तुतः आस इति भवेत्. So you have चोरय plus आम plus आस. In the same way you have पातय plus आम plus आस giving पातयामास. But Kalidasa takes the poetic liberty and separates it out, splits it out, and he says Patayam. So he says Pataya and Am, he combines that together. Asa goes somewhere else, and Prathamam comes in between. Mallinathen व्याख्याने सः क्रमः पुनः परिवर्तितः अस्ति. So in the explanation, Mallinatha says this thing means prathamam patayamasa. But what Kalidasa writes is patayam prathamamasa etad pramadikam. This does not have grammatical explanation. This is a mistake done by Kalidasa. Patayam prathamamasa ityetah sarvaha अपप्रयोगः iti paniniyaha. Those who are strict followers of the Paninian grammar, they will say this is not according to the rules of the grammar. एतत् प्रामादिकमेव इति वैयाकरणानां मतं. नो चेत् महाकवि प्रयोगात् तस्य साधुत्वं मन्तव्यम्. So first you write Mahakavyas like Kalidasa has written, and then you make one mistake and we will say it's okay. So Mahakavi Prayoga Tasya Sadhutvam. Because he has written so much work, a small mistake like that is acceptable. This is basically paying respect and ignoring the error. So Mahakavi Prayoga Tasya Sadhutvam Mantavyam, Parantu Ayam Apaniniya Prayogaha Eva Asti iti atra ashayah. इदानीम् एतत् सर्वम् उक्त्वा तदनन्तरं पुस्तके कश्चन सूक्ष्मः विषयः सरलः एव परन्तु तत्र निर्दिष्टः वर्तते. अयं क्रू भू नो चेत् अस् इति धातोः यः अनुप्रयोगः क्रियते. So you have chura, you have nicha, you have am, and then kru or bhu or asa comes. This anuprayoga is only a physical sequence of characters. क्रू इति धातोः अर्थः तत्र न स्वीक्रियते. अस इति धातोः भू धातोः अर्थः तत्र न स्वीक्रियते. So that there is no difference in three forms chorayan chakara, chorayam babhuva, chorayamasa. All the forms mean the same thing. The meaning is not to be considered. Not just that, the sakarmaka akarmaka property of क्रू धातु भू धातु and asa dhatu tasyapi chintanam na kriyate. The reason why this particular question comes is यदि तत्र मूलः धातुः अकर्मकः अस्ति तदनन्तरं क्रू इति सकर्मक धातोः तत्र अनुप्रयोगः भवति tarhi final form, should we consider it as akarmaka or should we consider it as sakarmaka इति तत्र कश्चन प्रश्नः भवितुम् अर्हति. अतः तस्य स्पष्टीकरणार्थम् अग्रे अस्माकं पुस्तके निर्दिष्टमस्ति क्रू धातुः भू धातुः अस धातुः अनुप्रयोगरूपेण यदा प्रयुज्यन्ते, not when they are used as standalone dhatus in the sentence. अनुप्रयोगरूपेण यदा एते धातवः प्रयुज्यन्ते तदा तेषाम् अर्थस्य त्यागः भवति, तेषां कर्मत्वस्य अपि त्यागः भवति. अतः अस धातुः भू धातुः क्रू धातुः एतेषां यत्र अनुप्रयोगः क्रियते तत्र एते धातवः स्वस्य कर्मकत्वं परित्यजन्ति. So asa dhatu is akarmaka, bhu dhatu is akarmaka, but you can happily add it to the sakarmaka dhatu and the final form will still be sakarmaka because the meaning of asa, bhu, kru is not being considered anywhere. अनेनैव प्रकारेण
क्रू धातुः सकर्मकः अस्ति, तथापि अकर्मकधातूनां रूपसिद्धौ अपि तस्य प्रयोगः अनुप्रयोगः अवश्यं भवति. So this is actually very obvious, and sometimes I feel this is like forcing a doubt in your mind and then giving an answer to the doubt. So when we say that it is anuprayoga, nobody would really think that if crew is sakarmaka, original dhatu is akarmaka, what will happen and so on. Parantu tadrisha prashnaha krutaha asti. The doubt has been forced and the answer has been told that the doubt is baseless. So tatra asadhatuh akarmakah asti uta sakarmakah asti tasya chintanam naiva avashyakam. अस्मिन्नेव सन्दर्भे शिशुपालवधस्य एकः श्लोकः उदाहरणरूपेण दीयते. पुनरेकवारम् अस्य श्लोकस्य अर्थः नावश्यकः. तत्र केवलम् अन्ते विद्यमाना इयं पङ्क्तिः तस्यात पत्रं बिभरां बभूवे. अत्र भ्रू इति मूलः धातुः अस्ति. तस्य लिट् लकारस्य रूपम् अत्र कृतमस्ति. कर्मणि लिट् लकारः अत्र अस्ति. So you have भ्रू and you want to do कर्मणि लिट्. So you have bhru, you have am, and then bhu dhatoh api karmani lit lakarasya rupam babhuve iti anuprayoga rupena prayujyate. अतः तत्र बिभराम बभूवे इत्यत्र भ्रू धातोः कर्मणि लिट् लकारः, तत्र आम प्रत्ययः, तदनन्तरं च भू धातोः अपि तादृशमेव कर्मणि लिट् लकारस्य रूपं प्रयुक्तमस्ति. अत्र इदम् उदाहरणं किमर्थं दत्तमिति चेत् भू इति धातुः अकर्मकः, परन्तु अत्र कर्मणि प्रयोगः कृतः अस्ति, भावे प्रयोगः नास्ति, कर्मणि प्रयोगः कृतः अस्ति. So why is this karmani prayoga done? Even a kid can answer that it is because bhru is a sakarmaka. भ्रू धातुः तत्र मुख्यः धातुः, सः सकर्मकः अस्ति, अतः तत्र कर्मणि प्रयोगः सम्भवति. भू is only an anuprayoga. Whether it is sakarmaka or akarmaka, we really do not care. तदेव अत्रापि आतपत्रम, दिस लास्ट पार्ट, आतपत्रम बिभराम बभूवे. आतपत्रम इत्युक्ते छत्रम, बिभराम बभूवे धृतमासीत् इति अर्थः. सो आतपत्रम बिभराम बभूवे इत्यत्र भूधातोः कर्मणि प्रयोगे तत्र लिट् लकारस्य रूपं प्रयुक्तमस्ति. किमर्थं? भ्रू इति तत्र मुख्यः धातुः, तस्य कर्मत्वं विद्यते, अतः भूधातोः अपि तादृशं रूपं सम्भवति. कर्मपदस्य उपस्थितौ भूधातोः प्रयोगः सम्भवति, because at the bottom there is no bhu dhatu carrying any meaning. It is simply a list of characters ba bhu ve, and therefore it doesn't really matter whether it is sakarmaka or akarmaka. अयमेव विषयः तत्र तत्त्वबोधिन्याम् अपि आम् प्रत्ययवत्क्रियोनुः प्रयोगस्य इति सूत्रे निर्दिष्टः अस्ति. Very simple to understand. Nanu. So he first introduces a doubt. Nanu करोति सकर्मकः भवति हि तु अकर्मकः इति कथम इहं तुल्यता. So how can we randomly replace crew with bhu or with as in an anuprayoga when suddenly the karmatva is changing? So Ramaha ghatam karoti. You cannot randomly replace karoti by saying Ramaha ghatam bhavati. The whole meaning will collapse. परंतु अत्र अनुप्रयोगे तादृशं कथं कर्तुं शक्नुमः इति प्रश्नः. And then he gives the answer to that. When the kru dhatu is used as an independent entity, only then sakarmaka akarmaka business has to be considered. यत्र अनुप्रयोगरूपेण तस्य प्रयोगः भवति तत्र तादृशं चिन्तनं नैव आवश्यकम् इति अत्र आशयः. तदेव अत्र स्पष्टीकृतमस्ति. यदा हि करोति हि उत्पादनार्थकः स्वातन्त्र्येण प्रयुज्यते, when used separately, तदा नियमेन सकर्मकत्वम्. Then you consider sakarmaka akarmaka and so on. यदा तु क्रियान्तर समानाधिकरणः used with a different verb like भ्रू, तादृशः करोति इति प्रयुज्यते. से जुहवाञ्चकार, हु इति धातुना सह जुहवाञ्चकार एंड सो ऑन. तदा यत् समानाधिकरणः करोति तस्य सकर्मकत्व अकर्मकत्वाभ्यां स्वयमपि तथा भावं भजते. Kru can be used in a sakarmaka fashion if the main dhatu is a sakarmaka. Kru dhatu can be used in the akarmaka fashion if the main dhatu is akarmaka. एवमेव भूधातु असधातु इत्येतेषां विषये अपि सकर्मकत्वं बोध्यम्.
If bhu gets used in along with the sakarmaka main verb, it will become sakarmaka iti ashayah. अतएव अनुप्रयुज्यमानाद् भवतेः सकर्मकत्वात् कर्मणि लिट् तथा च तस्यात् पत्रं बिभ्राम बभूवे तपर्तु पूर्तावपि मेधसां भरा विभावरीभिर् बिभराम बभूविरे. He gives various examples यत्र भूधातुः सकर्मकरूपेण तस्य अनुप्रयोगः कृतः अस्ति. अनेन प्रकारेण अत्र अस्मिन् पाठे अनुप्रयोगस्य आधारेण लिट् लकारस्य रूपाणि कथं कर्तव्यानि इति सर्वं विस्तरेण उक्त्वा अनुप्रयोगस्य विषये अर्थस्य परित्यागः भवति, कर्मणः कर्मत्वस्य परित्यागः भवति इति सर्वं निर्दिष्टमस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 95-शततमस्य पाठस्य अध्ययनं समाप्तम्. अत्रैव अस्माकं पुस्तके विद्यमानस्य लकारप्रकरणस्य अपि अध्ययनं समाप्तम्. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः.